अथ श्री सूर्याष्टकम्। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्माधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यश्च महाशूरं ब्रह्मा विष्णु महेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। ब्रह्मितं तेजः पुञ्जीचिं वायुराकाशमेव च प्रभुत्वं सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं लोककर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगतां नाथं ज्ञानप्रकाशमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम्। अपुत्रो लभते पुत्रं दारिद्रो धनवान् भवेत्। अमीशं मधुपानं च यः करोति रविर्दिने। सप्तजन्म भवेत् रोगी जन्म जन्म दरिद्रता। स्त्रीतैलमधुमांसानि ये त्यजन्ति रविर्दिने नव्यादिशोकदारिद्र्यं सूर्यलोकं च गच्छति। श्री सूर्याष्टकम्। ॐ तत्सत्। श्री सूर्यार्पणमस्तु। अथ श्री नवग्रहस्तोत्रम्। ॐ जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ दधिशङ्खतुषाराभं क्षीणोदर्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणम्। ॐ धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। ॐ प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। ॐ देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ॐ पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारीनृपाणां च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजाः पीडास्तस्कराग्निसमुद्भवः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। श्रीव्यासविरचितं नवग्रहस्तोत्रम्। ॐ तत्सत्। श्रीनवग्रहार्पणमस्तु। अथ श्रीरामद्वादशनामस्तोत्रम्। प्रथमं श्रीधरं विद्यात् द्वितीयं रघुनायकं तृतीयं रामचन्द्रं च चतुर्थं रावणान्तकं पञ्चमं लोकपूज्यं च षष्ठमं जानकीपतिं सप्तमं वासुदेवं च श्रीरामं चाष्टमं तथा नवमं जलदश्यामं दशमं लक्ष्मणाग्रजम् एकादशं च गोविन्दं द्वादशं सेतुबन्धनं द्वादशैतानि नामानि यः पठेत् श्रद्धयान्वितः अर्धरात्रे तु द्वादश्यां कुष्ठदारिद्र्यनाशनं
अरण्ये चैव सङ्ग्रामे अग्नौ भयनिवारणम् ब्रह्महत्यासुरापानम् गोहत्यादिनिवारणम् 7 वारं प्रपठेन्नित्यम् सर्वारिष्टनिवारणम् ग्रहणे च जले स्थित्वा नदीतीरे विशेषतः अश्वमेधशतं पुण्यम् ब्रह्मलोकं गमिष्यति। श्रीस्कन्दपुराणे उत्तरखण्डे श्री उमामहेश्वर संवादे श्रीरामचन्द्र 12 नाम स्तोत्रम्। ओं तत्सत् श्रीरामार्पणमस्तु। अथ सूर्य 12 नाम स्तोत्रम्। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तम् चतुर्थं तु प्रभाकरः पंचमं च सहस्रांशुः षष्ठं त्रैलोक्यलोचनः सप्तमं हरिदश्वश्च अष्टमं च विभावसुः नवमं दिनकरः प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयोमूर्तिः द्वादशं सूर्य एव च द्वादशैतानि नामानि प्रातः काले पठेन्नरः दुःस्वप्नः नाशनं सद्य सर्वसिद्धिः प्रजायते। ओम् अथ चाक्षुषोपनिषत् स्तोत्रम्। अथातश्चाक्षुषीं पठितां सिद्धविद्यां चक्षुरोगहरां व्याख्यास्यामः। यत् चक्षुरोगाः सर्वतो नश्यन्ति चाक्षुषी दीप्तिर्भविष्यति इति। तस्याश्चाक्षुषी विद्याया अहिर्बुन्द्य गायत्री छन्दः सूर्यो देवता चक्षुरोगनिवृत्तये जपे विनियोगः। ॐ चक्षुः चक्षुः चक्षुस्तेजः स्थिरो भव मां पाहि पाहि त्वरितं चक्षुरोगान् शमय शमय मम जातरूपं तेजो दर्शय दर्शय यथा अहम् अंधो न स्यां तथा कल्पय कल्पय कल्याणं कुरु कुरु यानि मम पूर्वजन्मोपार्जितानि चक्षुष्प्रतिरोधक दुष्कृतानि तानि सर्वाणि निर्मूलय निर्मूलय। ॐ नमश्चक्षुस्तेजोदात्रे दिव्याय भास्कराय ॐ नमः करुणाकराय अमृताय ॐ नमः सूर्याय ॐ नमो भगवते सूर्याय ॐ अक्षितेजसे नमः खेचराय नमः महते नमः रजसे नमः तमसे नमः। ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। उष्णो भगवान् शुचिरूपः हंसो भगवान् शुचिरप्रतिरूपः य इमं चक्षुष्मतिं विद्यां ब्राह्मणो नित्यमधिते न तस्याक्षिरोगो भवति न तस्य कुले अन्धो भवति। अष्टौ ब्राह्मणान् ग्राहयित्वा विद्यासिद्धिर्भवति। ॐ विश्वरूपं गृणनं जातवेदसं हिरण्यं पुरुषं ज्योतिरूपं तपन्तं विश्वस्य योनिं प्रतपन्तमुग्रं पुरः प्रजानाम् उदयस्त्येष सूर्यः। ॐ नमो भगवते आदित्याय अहोवाहिने स्वाहा। ॐ वयः सुपर्णा उपसेदुरिन्द्रं प्रियमेधारुषयो नादमानाः अपध्वान्तमर्णो हि पूर्ध्ये चक्षुमुर्मुग्ध्यस्मान्निधयेव ब्रह्मबद्धान्। पुण्डरीकाक्षाय नमः पुष्करेक्षणाय नमः अमलेक्षणाय नमः कमलेक्षणाय नमः विश्वरूपाय नमः महाविष्णवे नमः। ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव। चाक्षुषोपनिषत् श्रीसूर्यार्पणमस्तु। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि
तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि
तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि
तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्। ॐ आदित्याय च विद्महे सहस्रकिरणाय धीमहि तन्नो भानुः प्रचोदयात्।